ओम श्री गुरुभ्यो नमः हरि ओम नेत्राजन्यः निशाय स्वाहा नारायणाय स्वाहा भगवाय स्वाहा गोविंदाय नमः विष्णवे नमः मत्स्योदराय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरशनाय नमः वासुदेवाय नमः रंजनाय नमः दुर्गाय नमः पुरुषोत्तमाय नमः दक्षिताय नमः नरसिंहाय नमः शिवाय नमः ज्ञानाय नमः महेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः कृष्णदोभद्रशासः येते वर्गः येते शामरोगाणां ब्रह्मकर्मकर्मवेदों भोः ओम भुवः ओम स्वः ओम महः ओम तवः ओम तवः ओम सत्यं ओम चौदरे ओम भगवो देवसदेवः ज्योतिनः प्रचोदयतमः बोध्यदेवसंगम ब्रह्मोर्गोस्वं श्री भगवदाग्नेय भगवत्प्रीतये शिवेश्वरणे द्वितीयमुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्य अद्यब्रह्मणः द्वितीयपराध्ये श्वेतवराहकल्पे वैवस्वतमन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे हरदनन्दे मेरुदक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मत्समानं व्यावहारिकचान्द्रमानः श्रीप्लवनामसंवत्सरे शुभपक्षे शुभविदो शुभवासरे शुभनक्षत्र शुभयोगे शुभकरणे एवं न विशेषनिष्ठायाम् अस्यां शुभयोगे विमानस्य पुत्रस्यां गौतमस्वत्रस्य गोपालाचलनस्य अत्यवचनस्य यामिनस्य धामिनं सहब्रह्माणं गौतमस्वत्रस्य मणिरामाचलनस्य लक्ष्मीनरसिंहनस्य सहब्रह्माणं गौतमस्वत्रस्य कृष्णमाचलनस्य सूर्यमणिनस्य ऐश्वर्यनस्य हेमन्तनस्य सहब्रह्माणं ब्रह्मशिवत्रस्य अमृतनस्य कल्याणनस्य अक्षत्रक्षणस्य ऋतिकानस्य सहब्रह्माणं सनातनगोत्रस्य अश्वचार्यनस्य लक्ष्मीवाणी संतोषकुमारं नवज्योतिनस्य कार्तिकेयनस्य भारतीयनस्य स्वाधीनस्य सहब्रह्मम् उपनयनगोत्रस्य अशोक्यदनस्य रूपरिणस्य कौशिक्यदनस्य तुरजदनस्य सहब्रह्मन् सुवर्णगोत्रस्य चन्द्रमूर्तिनस्य वैशालिनस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटनारायणस्य श्रीदेवीनं साईमनस्करं साईमनोजनं सहकुटुम्बानां सिरुतलगोत्रस्य नारायणनन्दस्य अन्नपूर्णस्य श्यामसेनं कृष्णासायनं सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डस्य उमानन्दस्य साहित्यपुत्रस्य हिरण्यगोत्रस्य शरत्चन्द्रारेड्डं श्रीप्रियानन्दस्य विवेकानन्दस्य भगवान् कृष्णं शोभानं सहकुटुम्बानां कृतनगोत्रस्य हर्षवर्धनरेड्डिनन्दस्य मनीषानन्दस्य नित्यमादित्यं सहकुटुम्बान् साङ्ख्यानन्दस्य विजयनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य रोचनन्दस्य वल्लिकानन्दस्य श्रीनाथनन्दस्य श्रवन्तिनं सहस्रं सात्विकं सहकुटुम्बान् कश्यपगोत्रस्य मुखे जयसिंहनन्दस्य सोनिनन्दस्य विकासनन्द अभिषेकं सहकुटुम्बान् त्रिगुणगोत्रस्य मणिपालरेड्डस्य मन्दिरानन्दस्य श्रीरत्नं कवितानं सहकुटुम्बान् स्वपसेनगोत्रस्य महाशयनं श्रीरतानन्दस्य कृष्णानन्दस्य पार्वतीमयं सहकुटुम्बान् दामोदरगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनं सहकुटुम्बान् अपनसगोत्रस्य वंशेषं निवदनं सहकुटुम्बान् वैद्युतीयमहर्षिगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुवानिकं युवानसूर्यानं सहकुटुम्बान् गुरुचट्लगोत्रस्य विकासनन्दस्य पावननन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बान् नक्षत्रगोत्रस्य बालशङ्करनायडुनन्दस्य नायडुनन्दस्य रवि आनन्दनायडुनन्दस्य नीचनायडं सहकुटुम्बान् मेघुलपालगोत्रस्य मल्लेशनन्दस्य नागवनन्दस्य परमेश्वरं साहित्यनं माधवनं सहकुटुम्बान् उत्पलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मणिकानन्दस्य ज्ञानचैतन्यनन्दस्य वेङ्कटरमणस्य श्यामरणं सहकुटुम्बान् चिन्नकुलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनीश्वरं सात्विकनन्दस्य मल्लिकनन्दस्य मनम्मानं सहकुटुम्बान् मैलिपालगोत्रस्य बाबुरानन्दस्य शिवकुमारनन्दस्य कृष्णकर्णन्दस्य विनयगातिनं ऋतुवर्णं गियानं लोकानं सहकुटुम्बान् यादकुलगोत्रस्य मोहनरेड्डन्दस्य वाणि ऋषिकेशनं सहकुटुम्बान् हेरुकनगोत्रस्य वेणुगोपालरेड्डन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डन्दस्य हरिवर्धनरेड्डं सहकुटुम्बान् पशुपनैलगोत्रस्य शिवप्रसादनन्दस्य सौरिदिजनं सुब्बरमण्यस्य वेङ्कटरमणं सहकुटुम्बान् भारद्वाजगोत्रस्य वनिनं देशिनं मेघश्रीकान्तं सहकुटुम्बान् कौण्डिन्यगोत्रस्य नरेन्द्रगौणन्दस्य अनेकानं शशिधरं गौणदेशं स्थिरकानं साहित्यं कृतिकानं विनयकुमारं समन्विकानं सहकुटुम्बान् कौण्डिन्यगोत्रस्य श्रीधर गौणन्दस्य राधिकानं सौम्यानं विजयसायगौणं द्रव्यानं सहकुटुम्बान् कौण्डिन्यगोत्रस्य नागभूषणं गौणं स्वरूपं साहित्यं संगीतगं सहकुटुम्बान् जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य रणनन्दस्य फल्गुणं सहकुटुम्बान् रामानुजगोत्रस्य अन्दीपनन्दस्य श्रवणं श्रियान्तनं सहकुटुम्बान् भास्करब्रह्मशिवोत्रस्य नागराजनन्दस्य श्रीरतन शिवकुमारं आगमनं सहकुटुम्बान् रविकुलगोत्रस्य चन्द्रमौलिनन्दस्य नवरादेवीनन्दस्य पृथ्वीनं कृष्णनिर्वेनं सहकुटुम्बान् दिनकुलगोत्रस्य ईश्वररावणस्य सत्यवतीनन्दस्य लोकेशनन्दस्य अनितानन्दस्य श्रीजगन्नन्दस्य धीरनन्दस्य किशोरनन्दस्य श्रीरतनन्दस्य निखिलानन्दस्य निखितानन्दस्य कान्तिनन्दस्य निखिलनिजश्रीनं सहकुटुम्बान् मातृगोत्रस्य गौरीनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बान्
कौंडिन्यगोत्रस्य कनकराजनाम्यस्य सीतानाम्यस्य रत्तज्ञं सायक्षितानं जयब्रह्मणं उपनीलगोत्रस्य शिवशङ्कररेड्डीनाम्यस्य ज्योत्स्नानाम्यस्य सायुष्तानाम्यस्य अभिनवनं जयब्रह्मणं जिनकरगोत्रस्य पवनकुमारनाम्यस्य पद्मावती तिरङ्गनं सर्वनं जयब्रह्मणं वरिष्ठमहाराजगोत्रस्य किरणकुमारनाम्यस्य प्रियांकानाम्यस्य इप्सितानं जयरामणं जयब्रह्मणं दक्षिणमहामुनिगोत्रस्य शङ्करनाम्यस्य लक्ष्मीदेवीनाम्यस्य मनोहरनाम्यस्य भानुतेजनाम्यस्य मीरानाम्यस्य गौतमनं सहब्रह्मणं मार्कण्डेयगोत्रस्य अच्युतानं सुवर्णं संवेदनं चरितानं सहब्रह्मणं भारतगोत्रस्य साम्बशिवदेवनं चरितानं श्राव्यनं श्रुतेन प्रभादेवनं सहब्रह्मणं वसिष्ठमहर्षिगोत्रस्य सायिधनिष्ठानस्य श्रावणं श्रीहनुमं सहब्रह्मणं मार्कण्डेयगोत्रस्य राममोहननाम्यस्य एकानं चान्देक्षणं चरितानं सहब्रह्मणं छन्दकलगोत्रस्य संतोषमानं वेदनं सहब्रह्मणं गौतमगोत्रस्य पट्टाभि रामाचरणनाम्यस्य माधवनं सहब्रह्मणं हायगोत्रस्य रघुनन्दनाम्यस्य रामायणं सहब्रह्मणं माधुरीगोत्रस्य देवमन्दिरस्य लक्ष्मीलक्ष्यानं सहब्रह्मणं नगुरगोत्रस्य रवीन्द्रनाथरेड्डं सुभाष निहारिकरेड्डं कार्तिकरेड्डं रामसुब्बारेड्डी नागराजनं सहब्रह्मणं कश्यपरिशिवटस्य रविशनं सहब्रह्मणं कश्यपरिशिवटस्य गोविन्दकुमारनाम्यस्य अमानंस्य ऋतिकं मानसनं सहब्रह्मणं मुत्यम्मेडिगोत्रस्य सरोजिनीबाईनाम्यस्य भाग्यनं श्रीनिवासं योजनं सिद्धार्थनं सहस्रनं सहब्रह्मणं सौभाग्यगोत्रस्य इंदिराबाईनाम्यस्य मोहन शिवकुमारनं श्रुतीनां अभिषेकनं सहब्रह्मणं पुरीगोत्रस्य राजेन्द्रनाम्यस्य निर्माणं नितीशं नडीशं सहब्रह्मणं कुशलगोत्रस्य अभिषेकनं रेणुकानां मैत्रं देयांशं सहब्रह्मणं भारतराजगोत्रस्य दत्तिशनं समानं विनायकं सहब्रह्मणं मार्कण्डेयगोत्रस्य श्रीकान्ताम्यस्य महेश्वरनं अच्युतं मारुषं सहब्रह्मणं शिरोदगोत्रस्य विश्वनाथ प्रताप यादवनाम्यस्य सदनानाम्यस्य श्रेयांशं नितीशयादवनं सहब्रह्मणं पशुपनेटगोत्रस्य अशोककुमारं शरणं हरीशं विद्यानं धियानं स्नेहितानं सहब्रह्मणं पाण्डवगोत्रस्य बालकृष्णानाम्यस्य मन्दिरं नेवदं जयेशनं मेणचूरं देवांशं सहब्रह्मणं बडगुरुगोत्रस्य अर्घ्यवती देवीनाम्यस्य फणिकुमारं श्रीकरणं निष्कनं अर्जुनं पालसारणं रमेश वाचनं श्रीरामं सहब्रह्मणं दुर्गागोत्रस्य दयानं यदनाम्यस्य वराक्षीनाम्यस्य वाणेश नन्दनाम्यस्य नागराज यदनं सहब्रह्मणं कुलमानगोत्रस्य रोशन्नाम्यस्य हिन्दूनाम्यस्य अक्षितानं निष्ठानं सहब्रह्मणं अनवलगोत्रस्य सायकिरणाम्यस्य प्रतिभानं जन्मगणन्दनं सहब्रह्मणं पूजरगोत्रस्य नरसिंहानाम्यस्य विजयलक्ष्मणं चन्द्रकला चन्द्रशेखरं दादानं सहब्रह्मणं पूजरगोत्रस्य गीतश्रीनाम्यस्य राजनं चन्द्रहासनं प्रणतनं सहब्रह्मणं भारतगोत्रस्य रथं बालनं संजनं विजयारण्यनाम्यस्य ऐश्वर्यं अर्चितानं कार्तिकेयराजनं सहब्रह्मणं कौण्डिन्यगोत्रस्य जयराम गौडनाम्यस्य राणीनाम्यस्य अरुणकुमार निकेतनं हर्षवर्धनं सहब्रह्मणं चित्रवाडगोत्रस्य हरिप्रसाद रेड्डं ज्योतिं जितेन्द्र प्रसाद रेड्डं सहब्रह्मणं परशुराम गोत्रस्य जयकुमार कथादेवनं आरुद्राम आर्यनं सहब्रह्मणं कौण्डिन्यगोत्रस्य वासुगौणाम्यस्य काव्यानाम्यस्य प्रणवीनं ज्येष्ठनं सहब्रह्मणं आरुट्लगोत्रस्य हनुमन्तराणाम्यस्य लक्ष्मीनाम्यस्य पार्वनाम्यस्य स्वातिनाम्यस्य रुक्मिणं आदित्यनं सहब्रह्मणं सनातनगोत्रस्य रघुचारिनाम्यस्य लावण्यनाम्यस्य दीपकनं पवनं चिलीचरणं सहब्रह्मणं सनातनगोत्रस्य लोकश्रीनाम्यस्य हरुणाम्यस्य विनरानं देवमनं सहब्रह्मणं प्रमुनलगोत्रस्य कोटीश्वर रावणस्य श्रीशकुमारनंद वेंकट साईनं हर्षितानं सहब्रह्मणं गार्गीगोत्रस्य संजयरण्यंच रविनंच भास्करं सहब्रह्मणं पारखेगोत्रस्य सोमयानंस्य रूपादेवीनाम्यस्य शरण्यानाम्यस्य लितीशानाम्यस्य दिनेशानं सहब्रह्मणं शिवगोत्रस्य साईकिरणाम्यस्य हेमलतानं शैलजानाम्यस्य पद्मानं सहब्रह्मणं मुद्रुपालगोत्रस्य सुधाकरेड्डं सरोजनाम्यस्य वंशकृष्णं हरिजन सरादेवनं अयोकानं सहब्रह्मणं टमुडुर्गोत्रस्य वरुणकुमारेण दुष्मन कन्यामत मदन मोहन रेड्डं बुडक्षदेवनं सहब्रह्मणं कौण्डिन्यगोत्रस्य धनचक्र मौनाम्यस्य राजेश्वरीनाम्यस्य हर्षवर्धन गौडं सहब्रह्मणं सनातनगोत्रस्य सिद्धार्थनं वेदर्शनं शोभारण्यं सहब्रह्मणं मोदनगोत्रस्य राम गोपाल रेड्डंस्य श्रावणंच गोवर्धन रेड्डं विजयलक्ष्मणं सहब्रह्मणं मार्कण्डेयगोत्रस्य वेणुगोपालंस्य वाणेश्वरंच मनीतनं प्रद्विषणं सहब्रह्मणं कुम्भलगोत्रस्य चित्रडं पद्मनं राजेश्वरी नम्रतानं सहब्रह्मणं कदबालगोत्रस्य रविशङ्करं जयनं च महेश्वरं विजयलक्ष्मणं सहब्रह्मणं वरिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनाम्यस्य निर्वाणं सहब्रह्मणं भारतगोत्रस्य मधुनन्दन निखिलं सहब्रह्मणं काकरगोत्रस्य रामादेवनं च मनोजनं सूर्यरामं सहब्रह्मणं कौण्डिन्यगोत्रस्य श्रीहरिहर भास्करं कदम्बराश्रमानाम्यस्य मीनाक्षी देवीनं जयश्रीनं सहब्रह्मणं शङ्करगोत्रस्य अन्तःश्रीनाम्यस्य उषश्रीनाम्यस्य हंजनेरेड्डं प्रचेद्रेड्डं सहब्रह्मणं कौण्डिन्यगोत्रस्य वासुदेवनाम्यस्य सायुज्योति दीपांशं दर्शितं सावित्रेड्डं सहब्रह्मणं हिमगौडगोत्रस्य वीरप्रवीणरेड्डं चैतन्यनाम्यस्य आरुष्टाम्यस्य निर्वाणं सहब्रह्मणं शिवगोत्रस्य अंजनकुमारनाम्यस्य स्टेल्लानाम्यस्य सूर्यकुमारनाम्यस्य कार्तिकेयनं सहब्रह्मणं नागेन्द्रमहाराजगोत्रस्य रजतकुमारनाम्यस्य मनीषनाम्यस्य रेणुकानाम्यस्य
శ్రీకులందిశ్య భ్రూణం చ గౌతమ్ కుమారాన్ సహకుటుంబానం గౌతమ స్తోత్రస్య ఫణికుమారాన్ చైతన్యం చ వెంకటనాగరికృష్ణన్ సహకుటుంబానం సూర్యకులగోత్రస్య రాజేంద్రనాథ్ సూర్యకమానంస్య శివరామశివసన్నం బాలాది శృతినందిస్య బాలాది ప్రసాదనం కళావతినం సహకుటుంబం ధనుంజయగోత్రస్య వీర వెంకట సత్యనారాయణ వర్మనందిస్య వాణినందిస్య సుజనవర్మనందిస్య లక్ష్మీశ్రుతినందిస్య అయ్యానందిస్య ఋషీనం సహకుటుంబానం వశిష్ఠగోత్రస్య వెంకట సోమరాజునంద శిల్వనం ధ్యాన మధుసనం సహకుటుంబం త్రివత్సగోత్రస్య జగన్మోహన్ రావణందిస్య భావన సాయిమానసరం భారతనం సహకుటుంబం శ్రీ రాజనాథగోత్రస్య శ్రీ కళ్యాణనందిస్య సుధా రణినందిస్య శ్రీ వైష్ణవనం సహకుటుంబం రేణుగోత్రస్య అశ్విన్ రెడ్డినందిస్య పావనినందిస్య రెడ్డినందిస్య ప్రియాన్స్ రెడ్డి సహకుటుంబానం పితరగోత్రస్య राकेश नंदिस्य धर्ममान कोणाल गोत्रस्य दुर्गा प्रसाद नंदिस्य उपलक्ष्मी नंदिस्य विश्वंजन साई कुमार नंदिस्य शांत गुरुप्रियानं सहकुटुंबानं वर्णस्य गोत्रस्य अग्निमित्र नंदिस्य श्रुति नंदिस्य आरुष नंदिस्य ज्ञानेश्वर नंदिस्य रत्नमाला नंदिस्य सहकुटुंबानं रवि गोत्रस्य अरुण कुमार नंदिस्य बबीता नंदिस्य गुणाध्यानं च गुणवर्धनं सहकुटुंबानं रवि गोत्रस्य अरुण कुमार नंदिस्य सुतन दीक्षण सुपंचकरण चंद्रकलानं सहकुटुंबानं चिरुकुलगोत्रस्य मोहन रेड्डी श्रीधर श्रीलवणिकनंदिस्य श्री लक्ष्मणानंद राजारेड्डी सहकुटुंबानं कमंडलगोत्रस्य रमेगौनंद मंगमानं साईरामगौनं तुलसीनं सहकुटुंबानं श्रीशैलगोत्रस्य वेंकट पुरुषरन कार्तिक नंदिस्य मधुरिमानंदिस्य महालक्ष्मी साई दुर्गिनंदिस्य श्रीनिवास राणंदिस्य अतिवतिनं सहकुटुंबानं प्रवीणगोत्रस्य राजयनं संयमनंदिस्य कृष्णनंदिस्य गंगामणिनंदिस्य श्रीकांतं मधुरिनं गोत्रनं सहकुटुंबानं पचिकामगोत्रस्य राधाकृष्ण ममतनं दीपकनंदिस्य वैशाखं वेंकटराम लीलानं सहकुटुंबानं पशुपलेडी गोत्रस्य श्रीकांतनंदिस्य मतानंदिस्य श्रेयानंदिस्य मुकुंदनंदिस्य अनुराधनं सहकुटुंबानं कौंडिन्यगोत्रस्य श्रीनिवास राजनंदिस्य कृष्णकुमारनंदिस्य ऋषिकेशनंदिस्य जयलक्ष्मीनंदिस्य नवीननंदिस्य अभिज्ञानं सहकुटुंबानं भारतीयगोत्रस्य पल्लवीनंदिस्य हेमन्तनंदिस्य सिद्धार्थ शैलेन्द्रनंदिस्य भार्गवनंदिस्य चारुहासनंदिस्य सूर्यतेजनं सहकुटुंबानं रेचलगोत्रस्य चंद्रशेखरनंदिस्य माधुरीनंदिस्य साई कृष्णरेड्डी वज्रमानं सहकुटुंबानं कौंडिन्यगोत्रस्य श्रीधर्मनं त्रैदनंदिस्य अश्वतं परिणयनं सहकुटुंबानं यशोधगोत्रस्य प्रभाकरेड्डी वाणेश्वरनंदिस्य नागेश्वरनं सहकुटुंबानं कौंडिन्यगोत्रस्य नरसिंहनंदिस्य सुमित्रणंदिस्य लक्ष्मीपतिनंदिस्य गीतानंदिस्य वेदनं आरोग्यनं सहकुटुंबानं पुलिगोण्डगोत्रस्य दुर्गा वेंकटेश्वरनंदिस्य वेंकटरत्न सहकुटुंबानं राघवगोत्रस्य श्रीनिवासनंदिस्य पूर्णिमानंदिस्य राहुलनंदिस्य रमेशनं सहकुटुंबानं बलिचक्रगोत्रस्य वेंकटेश्वरनंदिस्य लक्ष्मीनंदिस्य वेंकट साई चैतन्यनं सहकुटुंबानं मुरागोत्रस्य विजयकुमारनंदिस्य नागलक्ष्मी वेंकटेश्वरनंदिस्य नंदिस्य आन्मीनं श्रेयानं साईकरं राजेश्वरनं सहकुटुंबानं गुणगोत्रस्य नागराजनंदिस्य कृष्णवेणनंदिस्य विनीतनंदिस्य अक्षितनंदिस्य रघुरामनं सहकुटुंबानं लीलागोत्रस्य श्रीनिवास दक्षिणनंदिस्य आदित्यनंदिस्य पादचारदनं सहकुटुंबानं कौंडिन्यगोत्रस्य नलिनंदिस्य श्रीकरणं धीरजनं संजयनं सहकुटुंबानं कन्नडक्षेत्रस्य विजयगोपालनंदिस्य लक्ष्मीकुमारनंदिस्य शरत्चन्द्रनंदिस्य लास्यानंदिस्य सिद्धादिदेशन्द्रनं सहकुटुंबानं सुरेशगिरिगोत्रस्य नागभूषणनंदिस्य ललितानंदिस्य वीरेन्द्रनंदिस्य उमनश्रीनंदिस्य आश्रितनंदिस्य अनिष्टनंदिस्य मध्यानंदिस्य अयानंदिस्य सहकुटुंबानं देवगोत्रस्य कुमारबाबूनंद प्रशान्तिनंदिस्य यजुर्वेदकुमारनंदिस्य वेंकटरमणनंदिस्य अनादनं सहकुटुंबानं सगमगोत्रस्य मधुसूदननंदिस्य पद्मावतीनंदिस्य हरिप्रसादनंदिस्य नंदिरानंदिस्य गगनानंदिस्य इंद्रप्रकाशं दशनं देवचनं सहकुटुंबानं पैडिपालगोत्रस्य अमरेन्द्ररेड्डनंदिस्य लिंगारेड्डनंदिस्य वसुमतीनंदिस्य विजयभास्करेड्डनंदिस्य हरिप्रियानंदिस्य तन्वीरेड्डनंदिस्य मनवीरेड्डनं सहकुटुंबानं जयशेखरगोत्रस्य किरणकुमारनंदिस्य माधवीनंदिस्य चिन्मयतनं लिंगनं सुभद्रनं सहकुटुंबानं भाग्यगोत्रस्य लिंगनंदिस्य लावणीनं चिन्नं मणिहासनं सहकुटुंबानं चंदेश्वरगोत्रस्य विवेकानन्दनंदिस्य लीलावतीनंदिस्य विक्रामनं भद्रनं मार्चनं मर्षिनं सहकुटुंबानं मीनागोत्रस्य मादिनं सहकुटुंबानं राजगोत्रस्य शेखरं दलितं दीक्षणं सहकुटुंबानं कपिलमार्षगोत्रस्य राजेश्वरनंदिस्य पुष्पानंदिस्य अभिषेकं श्रुतिप्रियानं सहकुटुंबानं मात्रेगोत्रस्य वेंकटगोपालकृष्णमूर्तिनंदिस्य सत्यभारनागचन्द्रनंदिस्य वेंकटसूर्य अच्युतरामचन्द्रनंदिस्य लीलाहरिप्रियनं सहकुटुंबानं मार्कण्डगोत्रस्य निवासं मार्कण्डं सहकुटुंबानं पुष्पनीलगोत्रस्य साईनाथं माधवनं सहकुटुंबानं रामगोत्रस्य धर्मेन्द्रनं शोभानं अच्युतं राधिकानं सहकुटुंबानं पैडिपालगोत्रस्य पारसाई विश्वनंदिस्य वेंकटरमणनंदिस्य दुर्गालक्ष्मीनंदिस्य नीलकण्ठानंदिस्य नागलक्ष्मीनं सहकुटुंबानं भार्गवेश्वरस्य वंशिष्ठनलितनं सहकुटुंबानं व्यासपतिगोत्रस्य पट्टाभिरामनंदिस्य लीलाहरि
बाल सरस्वती नाम से रविकुमार लक्ष्मीनाम आयतिरम जयगुणमान तेजलगोत्रस्य नरसिंह ललितानंद वरुणकुमार तरुणम मलयम जयगुणमान लक्ष्मीगोत्रस्य सुब्रह्मण्यम पलवनं नवेशं हरिजनं जयगुणम मीनागोत्रस्य श्रीनिवासान्निस्य विजयं मरुदेवं जयगुणमान सिद्धेश्वरगोत्रस्य अशोकनान्निस्य हेमलतान्निस्य राहुलनान्निस्य राकेशं शरणं निर्मलकुमार दिवाकरं मलितनं जयगुणमान बसवेश्वरगोत्रस्य रमेशकुमारान्निस्य सुवर्णं कार्तिकं जयगुणमान हिमदलगोत्रस्य कृष्णयान्निस्य रमानं शिवानं जयगुणमान मातृगोत्रस्य आदित्यं निहारिकानं जयगुणमान जयगोत्रस्य श्रीधरनान्निस्य प्रसन्नलक्ष्मीनान्निस्य दशरथनान्निस्य ये श्रीनं जयगुणं चोरलगोत्रस्य महेन्द्र यदुनान्निस्य कुमाराणीनान्निस्य स्नेहानं दायजनं मनुष्यं मलिकजनं मेत्तनं जयगुणं कौशिकगोत्रस्य अलोककुमारान्निस्य अंकितकुमारान्निस्य हिमानंद रियांशनं जयगुणं देवचगोत्रस्य चौर्यकुमारं मिशनं महर्षिनं दिग्विजयं जयगुणं जनाभगोत्रस्य बालयं जनाभावनान्निस्य आनन्दान्निस्य भोजनेनान्निस्य अनिश्रीलक्ष्मीनान्निस्य अमिलक्ष्मीनं जयगुणं वेदरसगोत्रस्य रामकृष्णं चितलस्य श्रीलक्ष्मण मानवपुराणं जयगुणं आर्यगोपालगोत्रस्य वेंकटस्वामिनान्निस्य रत्नावतीनान्निस्य नित्यसेनान्निस्य आदित्यनान्निस्य निजन्मनान्निस्य इंडप्पनं जयगुणं आनन्दशिवगोत्रस्य सन्मान्निस्य राजेश्वरं जयगुणं अक्षिन्द्रगोत्रस्य नरसिंहनान्निस्य स्वप्नानान्निस्य लक्ष्मीकान्तनान्निस्य हेमन्तनान्निस्य लक्ष्मीनान्निस्य साईशारदनं जयगुणं अक्षिन्द्रगोत्रस्य वेंकटेश्वरगोत्रस्य वेंकटरेड्डन्निस्य श्रीदेवीनान्निस्य अन्वयजनं जयगुणं वेंचलगोत्रस्य राघवेश्वररावुनान्निस्य रमादेवीनान्निस्य राधेकृष्णं जयादेवी लघुनागसाईशनं जयगुणं वेंचलगोत्रस्य वेणुमाधवान्निस्य मोहनेशनं नित्यसैद्य नेत्रसाईशनं जयगुणं अनन्तशिवगोत्रस्य हेमवासान्निस्य मञ्जुलानान्निस्य साईकृष्णनान्निस्य अखिलानं जयगुणं कशकृष्णगोत्रस्य निखिलनं मनुष्यनं जयगुणं पालकुलगोत्रस्य महेन्द्ररेड्डिनं गीतनान्निस्य ऋषिकरेड्डं जयगुणं चेल्लोजगोत्रस्य रविनान्निस्य राधिकानान्निस्य अविनाशान्निस्य वीरस्वामिनान्निस्य लक्ष्मीनं जयगुणं शिवगोत्रस्य शङ्करराजनं शीलदानान्निस्य ओंकारान्निस्य शिवायनं जयगुणं श्रीगलगोत्रस्य वेंकटनारायणान्निस्य सावित्रीनान्निस्य यतिराज श्रीनिवासान्निस्य मोहिनं जयगुणं परिपालगोत्रस्य कोटवीर वेंकटसत्यनारायणान्निस्य श्रीलक्ष्मीनान्निस्य साईदुर्गाप्रसन्नान्निस्य वेंकटतेजानं जयगुणं नागेश्वरगोत्रस्य श्रीनिवासान्निस्य स्वातिराणीनान्निस्य ऋषिकानान्निस्य ऋषिकानं जयगुणं सत्यकर्मशिवगोत्रस्य पौर्णिकाशान्निस्य नागरेकानं योगासनं पाण्डुनाथं पाटिमानं जयगुणं अक्षिन्द्रगोत्रस्य दीक्षापदिनं सत्यमानं शरणकुमारं साईकुमारं स्वातिनं जयगुणं गार्गेगोत्रस्य श्रीनिवासान्निस्य वसन्तनान्निस्य निहितानान्निस्य निकुञ्जयनं जयगुणं गणापुरं गोत्रस्य साईनान्निस्य लक्ष्मीनान्निस्य हेमन्तप्रसादनान्निस्य अन्यनान्निस्य साईगोत्रनान्निस्य अंगीजनं जयगुणं कौण्डिन्यगोत्रस्य पारिजातनान्निस्य वेंकटेशान्निस्य मञ्जुलानान्निस्य लक्ष्मीनरसिंहानं जयगुणं भद्रगोत्रस्य सुतानान्निस्य नागचन्द्रं नितिनं जयगुणं कौण्डिन्यगोत्रस्य वेंकटकृष्णमणिनान्निस्य अंजनी विजयकुसुमकुमारनान्निस्य विष्णुतेजकार्तिकनान्निस्य जयगुणं कौण्डिन्यगोत्रस्य प्रदीपनान्निस्य पद्मावतनान्निस्य वासन्तिनं बालमहेशं जयगुणं इन्द्रमहाविश्वगोत्रस्य विनोदमहेन्द्रं जयगुणं मुख्यनगोत्रस्य राजेन्द्रनान्निस्य विजितं ओंकारं अर्चनानं सहगुणं श्रीभगवदाग्नेय भगवद्गीता देवी कोशमेला पूजाञ्जलिसेवं ध्यानं महालक्ष्मी च विद्महे विष्णुपतिधीमहि तन्नो लक्ष्मी प्रचोदयात् ध्यानमूर्तयामि आवाहयामि सिंहासनार्थं नक्षत्रान् समर्पयामि पादयोः पार्थिव समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे अक्षतान् समर्पयामि धीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजाङ्गरिष्ये ओं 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 चतुर्थ्ये नमः नित्याय नमः श्रद्धाय नमः विभूत्ये नमः सुरभ्ये नमः परमात्मने नमः वाचे नमः पद्मालयाय नमः रत्नाय नमः ते नमः स्वाय सुदाय सुदाय धन्याय नमः हिरण्मयाय नमः लक्ष्म्याय नमः नित्यविष्णुदेवावत्याय नमः नित्याय नमः नित्याय नमः वसुधाय नमः वसुधारण्याय नमः गमनाय नमः कान्ताय नमः कामाक्षी नमः गोत्रसम्भवाय नमः अनुग्रहणाय नमः बुद्धये नमः अनगाय नमः स्वगाय नमः अरिवल्लभाय नमः नित्याय नमः लोकशोकविनाशिने आत्माने गणाय लोकमात्रे पद्मप्रिय पद्माक्षं पद्माक्षी नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रिये नमः रमाय नमः पद्ममालाधराय नमः देव्ये नमः पद्मिन्ये नमः पद्मनन्दिने नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादाभिमुख्ये नमः प्रभाय नमः चन्द्रोदय चन्द्रसुन्दर्ये चतुर्भुज इन्द्राय नमः निजचन्द्र महाराजने नमः पूज्ये नमः शिवाय नमः शिवगतिमूर्ति मधुराय नमः दावनासिने नमः पुष्करिणे नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः दुर्लिने नमः रोहाय नमः पुष्पिने नमः वसुन्धराय नमः उदाराङ्गाय नमः अरण्ये नमः हेममालिन्ये नमः धनधनाञ्जगत्ये नमः सिद्धये नमः श्रीणसौम्याय नमः नृपवेशमदानन्दाय नमः वरलक्ष्म्याय नमः वसुप्रदाय नमः हिरण्यपरागाराय नमः समुद्रधन्याय नमः जयाय नमः मङ्गलादेव्यै नमः विष्णुवाक्यास्तरसिताय नारायण समाशिताय नमः दारिद्र्यमर्दिन्याय नमः सर्वपत्रवाय नमः दुर्गाय नमः महाकार्याय
नमः विशुद्धवात्मने नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वरी नमः श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् दीपंदर्शन नैवेद्यं मूं भूर्भुवस्वदत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् निराजनानन्तरं शुद्ध आचमनीयं समर्पयामि मंत्रपुष्पं ओम राजाधिराजाय प्रथयनाहिने नमो वयं वै श्रवणाय ब्रह्मे समेङ्गामाङ्कामगामाय नमश्चन्द्रामेश्वरो वै श्रवणोदधातुः कुबेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्त्वमहं तस्य भूतेषु गुहायां विस्मृतिशतं यज्ञः षट्कारस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं गणपतिः भोज्योतिरसमृतं ब्रह्मपूर्वस्वरं वीरानसुरविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे सदा शिवं वेदोक्तवर्णदिव्य मंत्रपुष्पं नमस्कार शास्त्र नमस्कार अपराध नमस्कार पूजा समर्पयामि